महदहमादयुण्डमसृजन् यदनुग्रहतः अविद्याशबलं ब्रह्म ब्रह्मणो व्यक्तम् अव्यक्तात् महत् महतो अहङ्कारः अहङ्कारात् पञ्चतन्मात्रा। केषाञ्चित् मते महत्तत्त्वस्य इव वस्तुतः परिणतत्वात् महदादिरूपेण प्रधान एव परिणमति और तस्य सर्वव्यापकत्वं नाम तस्यैव अन्तर्यामितया प्रवेशः स्वीकार्यः। विश्वादिको तत्र श्रुतिः वर्तते। विश्वादिको को रुद्रः महर्षिः इति विश्वादिकत्वेन निखिलविकारोत्तीर्णस्य परमेश्वरस्य विकाररूप प्रपञ्चानुप्रवेशो न घटते। ततः परमेश्वरमन्त्रेण अन्तरेण विकाररूप प्रपञ्चस्य अनुप्रवेशः निखिलविकारोत्तीर्णस्य विश्वाधिकत्वेन विश्वादिको रुद्रो महर्षि इत्युक्त्या विश्वातीतत्वम् अत्र त्रिविधः पक्षः आगतः। एकः विश्वात्मकत्वं, विश्वोत्तीर्णत्वं, विश्वात्मकत्वं च। तो एवं विश्वाधिकत्वेन निखिलविकारोत्तीर्णस्य यदि महदादिरूपेण परिणामित्वं भवति तो तत्र परिणामः विकारी भवति। तत्त्वतो अन्यथा परिणामः विकारः भवति। यथा सुवर्णस्य कटकरुचक इत्यादि रूपेण परिणामः। तो तादृशस्य तादृशात् विकारात् उत्तीर्णस्य परमेश्वरस्य विकाररूप प्रपञ्चानुप्रवेशो न घटते। तत्र प्रवेशः पृथक् किमर्थं स्यात्? यदि कटकरुचक मकुटादिषु सुवर्णमेव तावद् वर्तते तो सुवर्णादिभिः आभरणानि निर्माय तस्मिन् पुनः सुवर्णस्य प्रवेशः न भवति। एवं प्रपञ्चानुप्रवेशः न घटते। ततः परमेश्वरमन्तरेण जीवादिषु एकतमः स्यात् अन्तर्यामी। जीवादिषु एकतमः महत्तत्वं वा स्यात्, विराट पुरुषः वा स्यात्, जीवः वा स्यात्। तो पूर्वपक्षः अत्र एकैकं कृत्वा पूर्वपक्षः न कृतं, त्रयाणाम् एकमुष्टम् एव पूर्वपक्षत्वेन स्थापनं कृतम्। ततः परमेश्वरमन्तरेण जीवादिषु एकतमः स्यात् अन्तर्यामी इति पूर्वपक्षे प्राप्ते ब्रूमः। पृथिव्यादि अन्तर्यामी पर्यन्त अन्तर्यामितया श्रूयमाणः परमेश्वर एव अर्थात ये पूर्वपक्षं व्यावर्तनाय स्वकीय सर्वादौ यत्राद्धान्तितं तत्तुपन्यस्यते। अन्तर्यामितया श्रूयमाणः परमेश्वर एव सर्वान्तरत्वादिधर्मव्यपदेशात्। तद्धर्मव्यपदेशात् इति सर्वान्तरत्वादि सर्वेषु अन्तः प्रविश्य अन्तः सञ्चरन्। अन्तर्यामी नाम अन्तः प्रविश्य यः यमयति स एव भवति अन्तर्यामी इति पूर्वपक्षे प्राप्ते ब्रूमः। पृथिव्यादि अन्तर्यामितया श्रूयमाणः परमेश्वर एव सर्वान्तरत्वादि धर्मव्यपदेशात्। अथर्वशिरसि च सोऽन्तरादन्तरं प्राविशत इति परमेश्वरस्यैव सर्वात्मतया अनुप्रवेशदर्शनात्। यह अंतः प्रविष्टः यथा पृथिव्यादिषु आकाश वायु जल और आकाश वायु अग्नि जल एतेषां पृथिव्यां प्रवेशः। जलतत्त्वे आकाश वायु अग्नेः प्रवेशः और एवं तत्रापि वायुः इत्यस्मिन् अग्नितत्त्वे आकाश वायुः वह्नेः प्रवेशः अथवा शब्दस्पर्श रूपाणां प्रवेशः। तो येषाम् अन्योन्य यः प्रविष्टः तेषामपि अन्तरत्वात् सर्वान्तरत्वं। तो सर्वान्तरत्वादि धर्मव्यपदेशात् पृथिव्यादि अन्तर्यामितया यः श्रुतियुक्तः स तु परमेश्वर एव भवति। जीवादिषु जीवः महत्तत्वं विराट पुरुषः वा न भवति। अथर्वशिरसि च सोऽन्तरादन्तरं प्राविशत इति परमेश्वरस्य यैव सर्वात्मतया अनुप्रवेशदर्शनात्। एव इति उक्त्या अन्येषां सर्वेषां व्यावर्तनं जातम्।
एतानि वा अमृतस्य नामधेयानि इति वर्णना इति श्रवणात् यथा विश्वादिको रुद्रः इति विश्वाधिकत्वं परमेश्वरस्य श्रूयते तथा विश्वरूपत्वम् अपि सर्वो वै रुद्रः इत्यादिषु। अत्र विश्वादिका इति विश्वोत्तीर्णत्वम् और विश्वादिकः इति इत्यस्मात् विश्वादिको रुद्रः इति विश्वाधिकत्वं परमेश्वरस्य श्रूयते तथा विश्वरूपत्वम् अपि सर्वो वै रुद्रः इत्यादिषु सर्वविकारानुप्रवेशेऽपि तद्विकारस्पर्शलेशोऽपि नास्ति खलु प्रतिपर्याय इति खलु प्रतिपर्यायम् अमृतशब्दप्रयोगात् एतदमृतमवयम् एतत् अमृत इति अन्तर्यामि ब्राह्मणे किं वर्तते अन्तर्यामि ब्राह्मणे त आत्मा अन्तर्याम्यमृतः एष त आत्मा अन्तर्याम्यमृतः। इष विश्वाधिकत्वेन निखिल विकारोत्तीर्णस्य परमेश्वरस्य ततः परमेश्वरमन्तरेण जीवादिषु एकतमः स्यादन्तर्यामी इति मीमांसितम्। तो तत्र प्रतिवचनम् अन्तर्यामि ब्राह्मणे एष तव आत्मा अन्तर्याम्यमृत इति श्रवणात् किं भवति विकारस्पर्शले सर्वविकार अनुप्रवेशेऽपि तद्विकार स्पर्शलेषु नास्ति। गीतासूक्तं भगवता अहं तेषु न ते मयि पश्य मे योगम ऐश्वरं मम ऐश्वरं योगम पश्य अहं तेषु न ते मयि। अखर्वशिरसि च यो वै रुद्रस्य भगवान् भूर्भुवस्वः सुवर्यश्च ब्रह्मा तस्मै वै नमो नमः इत्यादिना ब्रह्म विष्णु रुद्रसोम लक्ष्मी सरस्वती गणेश स्कंद इंद्रादि लोकपाल भूरादि सप्तलोक पृथिव्यादि पंचभूत सूर्य सोम ग्रह नक्षत्र कालादि रूपेण प्रत्येकम अभ्यासतो निरूप्यते परमेश्वर अर्थात सर्वव्यापक सर्वात्म्यत्वात् सर्वांतर्यामित्वात् अंतः प्रविश्य यमयति यद्वा यामित्वात् अंतर्यामी तस्मिन् गत्यर्थक धातुः अपि वर्तते। प्रत्येकम् अभ्यासतो निरूप्यते परमेश्वरः तत्रापि सकल चिदचित् तत्त्वानुप्रवेशात् अस्य अपुरुषार्थ संबंधो भवेत् इति शंकाया प्रतिपर्याय तच्चिदचित्वानुप्रवेशादस्य जड़ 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 चैतन्ययोः सह एव युगपत् प्रवेशेन तस्य पुरुषार्थत्वं केनापि पुरुषेण तस्य अर्थत्वं न भवति। तस्य अधिगमेन कश्चित् मोक्षादि सर्वानर्थनिवृत्ति परमानंद प्राप्तिः यद्वा पाप्मना उद्गमनम् और बंधादिप्या मोक्षः इत्यादि फलं न भविष्यति अतएव पुरुषार्थ संबंधः न भवेत् इति शंकायां प्रतिपर्यायम् ऐश्वर्यादि मंगल गुण संबंधः विधायी भगवत शब्दप्रयोगः कृतः। भगवान् इति ये अथर्वशिरसि एवं लिखितं भगवान् भूर्भुवस्वः यश्च ब्रह्मा तस्मै वै नमो नमः। यदि भगवान् इति पदस्य प्रयोगः न स्यात् तर्हि केनापि कस्यापि अर्थत्वाभावात् तत्र पुरुषार्थ संयोगः पुरुषार्थ संबंधः न भविष्यत् न अभविष्यत्। ततः सर्वाधिकः सर्वात्मा स च शिवः परमेश्वरः इति युक्तमेव। यदुक्तं प्रधानादीनाम् अन्तर्यामित्वम् उचितम् इति तत्परिहरति। प्रधानादीनाम् अन्तर्यामित्वम् यत् उचितं यत् प्रोक्तं तद्वितीयेन सूत्रेण अग्रिमेण सूत्रेण तद् निरस्यते। न च स्मार्तम् अतद्धर्माभिलापात् शारीरस्य शारीरः जीवः न च स्मार्तं प्रधानम् अन्तर्यामी। स्मार्तम् इति प्रधानम् इत्यस्य पर्यायः स्मार्तं स्मृत्युक्तं प्रधानम्।
संगति प्रदर्शन पूर्वकं उत्तराधिकरणम् अवतारयति। सर्वज्ञस्य इति विभुत्वोपपादकं सर्वज्ञत्वादिविशेषणत्रयं सर्वज्ञत्वं सकलप्रपंच परोक्षीकरणं सर्वशक्तिमत्वं तदुपादानत्वं सर्वानुग्राहकत्वं तत्सत्ता स्फूर्ति प्रदत्तम्। ये सर्वज्ञत्वादि, ये सर्वज्ञत्व पुरा आसीत् सर्वकर्ता सर्वज्ञत्वं सर्वान्तर्यामित्वं तत्र सर्वान्तर्यामित्वे सर्वज्ञत्वं सकलप्रपंच अपरोक्षीकरणम् सर्वज्ञत्वं संपूर्णं प्रपंचजातं करतलगत आमलकवत् यः परोक्षीकरोति तस्य नाम सर्वज्ञत्वम् अपरोक्षीकरोति। अत्र सर्वज्ञत्वं सर्वरूपत्वं ज्ञप्तिमात्रत्वम् इति रूपेण न परिभाषितं, किन्तु सर्वज्ञत्वं सर्वं जानाति। युगपद एव सर्वं करतलगत आमलकवत् सर्वं जानाति तस्य नाम सर्वज्ञः। सर्वशक्तिमत्वं तदुपादानत्वं सर्वानुग्राहकत्वं तत्सत्ता स्फूर्ति प्रदत्तम्। अंतर्याम्यादि अधिदैवादिषु तद्धर्मविदेशात् बृहदारण्यकोपनिषद्गतं विषयवाक्यम् उदाहरति अंतर्यामी ब्राह्मण इति। स आत्मा इति माध्यन्दिनानां पाठः और एषत आत्मा इति काण्वपाठः। यतो हि यत्र मूले श्रीकण्ठाचार्येण काण्वपाठः स्वीकृतं। काण्वपाठे एषत आत्मा अंतर्याम्यमृतः अमृतम् और वाजसनेय्य माध्यन्दिनीयानां पाठः सते आत्मा इति माध्यन्दिनीय पाठः। पृथ्वी जल अग्नि अंतरिक्ष वायु आदित्यादि दिक् चंद्र तारक तमः प्रभृतिषु आत्मपर्यन्तेषु अखिल वस्तुषु अंतर्यामितया श्रूयमाणः परमेश्वरः तदन्यो वा इति परमेश्वरे हेय सकल प्रपंचानुप्रवेश संभवाभ्याम् प्रथमं प्रथमः संशयः येषु सर्वान्तर्यामितया व्याप्तः श्रूयमाणः परमेश्वरः भवति तद्व्यतिरिक्तः कश्चिदन्यः जीवः विराट पुरुषः महत्तत्वं वा भवति इति संशये प्रथमं संशयः परमेश्वरे हेय सकल प्रपंचानुप्रवेश संभव असंभवाभ्याम्। तो तत्र आदौ यदि परमेश्वरः तो परमेश्वरे प्रपंचस्य तुच्छत्वं परमेश्वर दृष्ट्या सकल प्रपंचस्य यदि हेयत्वं तो हेय प्रपंचानुप्रवेशे परमेश्वरस्य प्रवेशः संभवति न वा संभवति इति प्रथमः संशयः। ततस्तदन्यकूटौ प्रवेश अनुप्रवेश संभवाभ्याम असंभवाभ्याम प्रथमः संशयः परमेश्वरः वा परमेश्वर अन्यः कश्चित् वा और ततस्तदन्यकूटौ जीवौ विराट पुरुषः प्रधानं वा इति द्वितीयः। पृथिव्यादि अनुप्रवेशस्य जीवादित्रय साधारण्यात् संशयः जीवपक्षे तावत् सर्वानुप्रवेशम् उपपादयति स्वोपार्जित इति एकस्य जीवस्य सकल प्रपंचानुप्रवेशाभावात् पृथिव्यादि पर्यायगता यद शब्दाः तदधिष्ठात्र जीव विशेष पराः इमं च लोकं परं च लोकं सर्वाणि च भूतानि योऽन्तरो यमयति इति एकवचनं जीव समुदाय अभिप्राय। इमं च लोकं परं च लोकं सर्वाणि च भूतानि यः अन्तरः यमति यः इति एकवचनं यः एकला यमयति। तो एकवचनं जीव समुदायाभिप्राय अत्र क्वचित् जातौ एकवचनम् इति
व्याकरणरीत्या जातौ एकवचनं भवति। तत्र मम ध्वनिः श्रूयते? दिवाकर महाभाग। श्रूयते स्वामीचरण। पृथिव्यादि अनुप्रवेशस्य जीवादित्रयसाधारण्यात् संशयः कुतस्मात् प्राप्तम्? जीवः विराट पुरुषः प्रधानं वा इति संशयः कथं जातम्? पृथिव्यादि अनुप्रवेशस्य जीवादित्रयसाधारण्यात् संशयः। जीवपक्षे तावत् प्रवेशम् उपपादयति स्वोपार्जित। एक एव जीव स्वप्रारब्धवशात् ये नाना योनिषु पृथ्वीचराः जलचराः वह्निमय अग्निमयाः तत्तत् भोगानाम् अनुरूपं पृथिव्यादिषु प्रविशति। तो स्वोपार्जित एकस्य जीवस्य सकल प्रपञ्चानुप्रवेशाभावात् जीवानां नानात्वम् और विसदृशाः भवन्ति जीवाः सर्वेपि नाना भवन्ति। तो एकैकस्य जीवस्य तत्र प्रवेशं मुख्य एकजीववाद पक्षे अपि तत्र प्रवेशः न भवति। यतो हि मुख्य एकजीववाद पक्षे प्रपञ्चस्य मिथ्यात्वम् आरोपिताकारत्वम् अवश्यमेव अंगीकार्यम्। तो तस्मिन् पक्षे जीवाः भवन्ति जीवाभासः चिदाभासः वा। तो येषाम् अन्तर्यामितया प्रवेशादीनां कश्चित् औचित्यं नास्ति। इयं पृथिवी न वा तत्र इमं चलो अच्छा तत्र तत्सर्वानुप्रवेशम् उपपादयति सो एकस्य जीवस्य सकल प्रपञ्चानुप्रवेशाभावात् पृथिव्यादिपर्यायगता यद शब्दाः तदधिष्ठातृजीव विशेषपराः। पृथिव्यादिपर्यायगता यद शब्दाः तद अधिष्ठातृजीव विशेषपरा। तो तदश्चित् जीव विशेषः
भवति केनचित् योगादिसिद्धिं प्राप्तः जीवविशेषः एषु अन्तर्यामितया प्रवेष्टुं शक्नोति। आत्मनि तिष्ठन् इत्यादि आत्मेश्वरवत् नियन्त्रन्तराभावा अभिप्रायम्। आत्मनि तिष्ठन् अत्र आत्मा ईश्वरत्ववत् आत्मनः यथा आत्मा प्रविष्टः ईश्वरवत् अन्तर्यामितया नियमयति एवं नियन्त्रन्तराभावाभिप्रायम्। तत्र जीवादिषु जीवादीनां तत्र नियन्त्रन्तराभावाभिप्रायम्। आत्मा और ईश्वर इत्यादि व्यतिरिक्तः भिन्नः कश्चित् जीवः इति पूर्वपक्षः। यं पृथिवी न वेद इत्यादिकं निकृष्टस्वरूपाज्ञानाभिप्रायं च जीवे योजनीयम्। तो निकृष्ट स्वरूप अज्ञानाभिप्रायं यम पृथ्वी न वेद यतो ही पृथ्वी निकृष्टतरा और उत्कृष्टतरः जीवः अतएव तत्र यम पृथ्वी न वेद इति वाक्यांशः जीवपक्षे सुसंगतम्। द्वितीय पूर्वपक्षम् उपपादयति सकल इति अस्मिन् पक्षे य इत्येकवचनं विज्ञानात्मनियन्त्रित्वं च मुख्यम् उच्यते। एकः पूर्वपक्षः स्पष्टं जातं प्रथमः एवं शिवं मणि जी स्वामीचरण। जीव पक्ष द्वितीयः पक्ष विराट पुरुष और महत्तत्व इति द्वितीयः पक्षः इदानीम् आरभ्यते। इदानीं द्वितीय पूर्वपक्षम् उपपादयति सकल इति। अस्मिन् पक्षे य इति एकवचनं विज्ञानात्मनियन्त्रित्वं च मुख्यम् उपपद्यते। य पृथिव्यामन्तरे संचरन् इमं च लोकं च परं च लोकं सर्वाणि भूतानि इति बहुवचन व्यपदेशः। येषु यः संचरति स एकः अन्तरो यमयति यो अन्तरो यमयति इति एकवचनम्। तो पुरा जीव समुदायाभिप्रायं जातौ एकवचनम् इति युक्तिः अपि अत्र न स्वीकार्य। अस्मिन् पक्षे य इत्येकवचनं विज्ञानात्मनियन्त्रित्वं च मुख्यम् उपपद्यते। सुबालोपनिषदि यस्य पृथिवी शरीरं यः पृथिवीमन्तरे संचरन् यं पृथिवी न वेद यस्य आपः शरीरम् इत्यादि उपक्रम्य एष सर्वभूतान्तरात्मा अपहत पाप्मा दिव्यो देव एको नारायण इति अन्तर्यामिनि नारायण प्रयोगोऽपि संगच्छते। ये किमत्र किम् अस्य कोऽभिप्रायः तत्र नारायण इति श्रुतिः विराट पुरुषत्व प्रतिपादनाय। श्रुत्यन्तरेभ्यः यथा एकस्मिन् श्रुतिः का वर्तते अन्तर्यामिनि नारायणपदप्रयोगोऽपि संगच्छते। यदि यत्र विराट पुरुषः सहस्रशीर्षत्वादिविशिष्ट चिदशक्त्यवस्थारूपः परनारायणो विवक्षितः यदि वा हिरण्यगर्भः उभयथा विसङ्गच्छते उभयत्रापि नारायण शब्द प्रसिद्धो प्राग्दर्शितति। पुरा एकवारं यथा सिद्धनारायण ऋषिः सिद्धनारायणः देवता साध्यनारायणः ऋषिः। तो एकस्मिन्नेव नारायणे साध्य और साधकत्व भावं आसाद्य तस्यैव परनारायणत्वं प्रनारायणत्वं प्रतिपादितम्। अथवा इत्यनेन तृतीय पूर्वपक्षे स्वारस्याभावो व्यञ्जितः। अचेतनस्य प्रधानस्य द्वितीय पक्षः पूर्वपक्षः तत्र पूर्वपक्षं स्पष्टीकर्तुं बाध्यबाधाय बाध्यबोध इति न्यायेन पूर्वपक्षे जीवत्वं जीवविशेषत्वं वा परिकल्प्य और द्वितीय पक्षे विराट पुरुष इति पक्षं पुरस्कृत्य तेषां पूर्वपक्षं स्पष्टतरं यदि ज्ञायते तर्हि एव तस्य बाधः शक्यते इति कृत्वा पुनः पूर्वपक्षस्य विस्तरेण विवेचनं क्रियते। यदि वा हिरण्यगर्भ उभयथापि संगच्छते उभयत्रापि नारायणशब्दप्रसिद्धे प्राग्दर्शितत्वात्। अथवा इत्यनेन तृतीय पूर्वपक्षे स्वारस्याभावः व्यञ्जितः।
अथवा इति वैकल्पिकेन तत्र यदि जीवपक्षः निरस्यते और विराट पुरुषपक्षः निरस्यते तर्हि किमवशिष्टं प्रधानपक्षः एव तावत् प्रधानपक्ष एव अन्तर्यामी इति अचेतनप्रधान एव अन्तर्यामी इति सिद्ध्यति इति अवशिष्यते। चेतन अचेतनस्य प्रधानस्य व्यापकत्वेपि तस्मिन् दृष्टो दृष्टा तस्मिन् अदृष्टो दृष्टा श्रुतश्रोता अवतो मन्ता अभिज्ञातो विज्ञाता इति वाक्यशेषे श्रुतानाम् अदृष्टत्वादीनां सम्भवेपि दृष्टत्वादीनाम् आत्मश्रुतेः नियन्त्रित्वस्य मुख्यतया तस्मिन् असम्भवात्। अचेतने यद्यपि अचेतने व्यापकत्वे का बाधा नास्ति। अचेतनम् ईक्षतेर्ना शब्दम् इत्यस्य अस्माकम् आचार्यैः यादृशः अर्थः कृतः स एव अर्थः अत्र ऊहनीयः। अचेतनस्य प्रधानस्य व्यापकत्वेपि ये अयः पिण्डे यथा अग्निः व्याप्नोति उभयोः अचेतनत्वे अयः पिण्डः अचेतनं वह्निः अचेतनं तर्हि व्याप्य व्यापकभावः एवं व्यापकत्वेपि तस्मिन् अदृष्टो दृष्टा अश्रुतः श्रोता मन्तो मन्ता अविज्ञातो ज्ञात्वा इति वाक्यशेषः वर्तते तत्र बाधा समाया। तत्र अचेतनस्य प्रधानस्य दृष्टत्वं श्रोतृत्वं मंतृत्वं ज्ञातृत्वं विज्ञातृत्वम् इत्यादि न सिद्ध्यन्ते। श्रुतानाम् ओम तत्सर्वब्रह्मणे नमः। श्रुतानाम् अदृष्टत्वादीनां सम्भवेपि दृष्टत्वादीनाम् आत्मश्रुतेः नियन्त्रित्वस्य मुख्यतया तस्मिन् अचेतने प्रधाने असम्भवात्। ननु परमेश्वरस्यापि व्यापकत्वात् तस्मिन्नपि सर्वप्रपञ्च नियन्त्रत्वं सम्भवति कथं पूर्वपक्षे तत्प्रतिक्षेपः आशंक्याः विश्वाधिकः। परमेश्वरपक्षः येषां त्रयाणां व्यावर्तने कृते सति किम् अवशिष्यते परमेश्वर एव। परमेश्वरस्य व्यापकत्वात् परमेश्वरेऽपि सर्वप्रपञ्च नियन्त्रित्वं न सम्भवति तत् कथं पूर्वपक्षे तत्प्रतिक्षेपः। परमेश्वरस्य व्यापकत्वे सति तस्मिन् प्रपञ्च नियन्त्रत्वं भवति। एवं जीवस्य और विराट पुरुषस्य व्यापकत्वेऽपि प्रपञ्च नियन्त्रत्वं कथं न स्यात्। अयमाशयः विश्वाधिकः। अत्र विश्वाधिकः रुद्रो महर्षिः इति श्वेताश्वतरवचनात् अयमाशयः परमेश्वरस्य सर्वान्तर्यामित्वं पृथिव्यादिस्थानेषु शरीरविशेषवत्तया जीवविभुत्ववादी जीवसाधारणेन व्यापकता मात्रेण वा। तो तत्प्रतिक्षेपः कथं क्रियते। सर्वप्रपञ्चनियन्त्रत्वं तत्र यद्यद् व्यापकत्वं परमेश्वरः सर्वान्तर्यामी अतएव सर्वनियामक नियन्ता पृथिव्यादिस्थानेषु शरीरविशेषतया जीवविभुत्ववादे यदि जीवस्य एव तत्र स्यात् जीवविभुत्ववादः जीवसाधारणेन व्यापकता मात्रेणैव प्रपञ्च सर्वान्तर्यामित्वं तु न भवति। आद्ये रेते पुरीषादि सकल हेय प्रविष्ट शरीरवत्तया परमेश्वरस्य विश्वाधिकत्वभङ्गप्रसङ्गः। तो जीवसाधारणेनैव पृथिव्यादिस्थानेषु अन्तर्यामित्वं तत्र जीवसाधारणेन वा भवति यद्वा जीवविभुत्ववादी जीवसाधारणेन वा भवति और व्यापकता मात्रेण वा भवति। यदि जीवसाधारण पक्षे तो रेत विण्मूत्र पुरुषादि सकल हेय वस्तु अनुप्रविष्ट शरीरवत्तया जीवस्य शारीरः स शरीरे एतेषां संघाते एव भवति। यस्मिन् ये वाक्यं किं वर्तते देहे स्थिमांस रुधिरेभिमतिं त्यजत्वं
जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको वैराग्यरागरसिको भवभक्तिनिष्ठः आत्मदेववचनं पितरं प्रति आत्मदेवं प्रति गोकर्णवचनम् आत्मदेवं प्रति एवं विश्वाधिकत्वभङ्गप्रसङ्गः द्वितीये नियन्त्रित्वाभावप्रसङ्गः जीवसाधारण जीवत्वपक्षे विश्वाधिकत्वभङ्गप्रसङ्गः और व्यापकता मात्र पक्षे जीव नियंत्रित्वा संभव प्रसंगः द्वितीये नियंत्रित्वं न संभव शरीरवतामेव तक्षाद एव तक्षकादीनां वास्यादि नियंत्रत्व दर्शनात् स्वशरीर नियमनेपि तेनैव शरीरेण शरीरवत्वात् यथा ये बसी ये न तक्षकाः काष्ठं निर्नाद काष्ठादि व्यापारं करोति तेन तेषां नियामकत्वं तक्षकस्य एव भवति ये बासी टंक इत्यादि साहाय्येन उपकरणेन तक्षकः काष्ठपात्राणि अथवा काष्ठ वस्तूनि निर्माति तद्वत् स्वशरीर नियमनेपि यथा तक्षकस्य वास्यादि नियन्त्रत्वं भवति तेनैव शरीरेण शरीरवत्वात् न च परमेश्वरोऽपि नियम्य पृथिव्यादि शरीरेणैव शरीरवान् वान्यस्य पृथिवी शरीरम् इत्यादि आम्नानात् इति वाच्यम् यस्य पृथिवी शरीरं तत्र तक्षादीनां केवलं नियन्तृत्वं तस्य भवति तो स्वशरीरित्वं तत्र न भवति शरीरवतां तक्षकादीनां वस्यादि उपकरणेभ्यः एतेषां नियन्तृत्वं भवति किन्तु तक्षादि उपकरणानां वसी इत्यादीनां वसीकुद्दालादीनां तु शरीरत्वं न भवति न च परमेश्वरेऽपि नियम्य पृथिव्यादि शरीरेणैव शरीर अन्यस्य पृथिवी शरीरम् इत्यादि आम्नानात् इति वाच्यम् तो तद्वत् परमेश्वरेऽपि एवं न भवति अन्येन नियम्यमानस्य शरीरस्य नियमने शरीरान्तरेण शरीरवत्तस्य प्रयोजकत्वदर्शनेन पृथिव्यादि शरीराणां च तत्तद् अभिमानी जीवैः नियम्यमानत्वेन तन्नियमने शरीरान्तरावश्यं भावात् शरीरान्तरावश्यं भावात् तेन अनवस्था भविष्यति एकस्य शरीरस्य कश्चित् शरीर अपरं शरीरम् उद्दिश्य तस्य नियामकत्वं स्यात् चेत् तस्य कश्चित् अपरः नियन्ता स्यात् तस्य अपरः भूयः कश्चित् अन्यः नियन्ता स्यात् एवम् अनवस्थादोषात् अनवस्थादोषः प्रसज्येत शरीरान्तरं विना स्वमहिम प्रतिष्ठे ब्रह्मणि यः पृथिव्यां तिष्ठन् इत्यादिषु श्रुतायाः पृथिव्यादिषु स्थितेर उपपादना सम्प्रमाणस्य यः पृथिव्यां तिष्ठन् इत्यादिषु पृथिव्यां तिष्ठन् तत्र पृथिव्यादिषु स्थितिः भवति इति अनेन ईदृशो अर्थः न निष्पद्यते अपि च अदृष्टो दृष्टा इत्यादि वाक्यशेषे दर्शनादीनि परमेश्वर विषय साक्षात्कार श्रवण मनन निदिध्यासन रूपाणि वाच्यानि आत्मा वारे दृष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यः आत्मनो वा अरे दर्शनेन श्रवणेन मत्या विज्ञानेन आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाते इत्यादि क्रमणैकरूपत्वात् रूप्यात् ऐकरूप्यम् अनुक्रमणस्य ऐकरूप्यम् अत्र भवति केषां दृष्टव्यं दृष्टव्यः श्रोतव्यो मंतव्यो निदिध्यासितव्यः तो दृष्टव्यः दर्शनेन श्रोतव्यः श्रवणेन और मंतव्यः मननेन मत्या निदिध्यासितव्यः विज्ञानेन आत्मनि
खलु वरे दृष्टेषु ते मते विज्ञाते अत्र अनुक्रमणे ऐकरूप्यत्वात् सर्वेषां दर्शनम् आरभ्य निधिध्यासनपर्यन्तानाम् अनुक्रमणिका वर्तते। एतेषां मध्ये श्रवणानन्तरं दर्शनानन्तरं श्रवणं कुर्यात्, श्रवणानन्तरं मननं भवति, मननानन्तरं विज्ञानं भवति। एवम् अस्य अनुक्रमणिका वर्तते। अनुक्रमणिकायाः ऐकरूप्यम्। न च परमेश्वरे श्रवणमनननिधिध्यासन साक्षात्कारादि विषयं तद्वत्त्वं च जीव इव संभवति। जीव एव इति पूर्वपक्षे परमेश्वरे श्रवणमनननिधिध्यासन साक्षात्कार विषयत्वं न संभवति। परमेश्वरः सुप्रकाशात्मा स्वसंविदाकारतया स्वात्मानं जानाति। तस्य ग्रन्थान्तरेव परमेश्वरः ईदृशः तादृशः तत्र मननं कृत्वा और श्रवणं निधिध्यासनादिकं परमेश्वरे तु न भवति। तो तदवत्त्वं च जीव इव परमेश्वरेण संभवति। न चात्र दर्शनादीनि चक्षुश्रोत्रमनोबुद्धिजन्यज्ञानानि विवक्षणीयानि। यथा श्रवणं शब्दस्य श्रवणषष्कुल्यां प्रवेशमात्रं न भवति, एवमेव दर्शनं चक्षुषा रूपस्य उपलब्धेः विषयेन्द्रियसन्निकर्षजन्या प्रतीतिरेव अत्र दर्शनं न भवति। द्रष्टव्यः दर्शनेन द्रष्टव्यः। तर्ह्येव दर्शनशास्त्रस्य पूजितविचारत्वं तर्ह्येव भवति। यतो हि लौकिकानां चर्मचक्षुषा यदवलोक्यते तद्दार्शनिकैः शास्त्रचक्षुषा अधिगम्यते और तत्र स्वमतं स्थाप्यते। दर्शनादीनि रूपालोकनादिरूपाणि विवक्षणीयानि इति चेत् न तथा सति नान्योतोस्ति दृष्टा नान्योतोस्ति श्रोता इत्यादि समनन्तर संदर्भ अन्वयापत्ते। श्रोतव्यो मंतव्यो निध्यासितव्यः इत्यत्र कश्चित् अन्यः चैत्रः तैश्चेन दृष्टः मैत्रेण श्रुतम् और यज्ञदत्तेन मननं कृतम् और विष्णुदत्तः निधिध्यासनं कुर्यात् इत्यादि नहीं एकाधिकरणे तत्र एक अनुक्रमण एकरूप्यत्वात् अनुक्रमणे ऐक्यरूप्यं भवति। न हि परमेश्वर व्यतिरेकेण रूपालोकनादिं लोकादिमान् अन्यो नास्ति इति निषेद्धुं शक्यते। न च तस्य तस्मिन् ग्रामे अयमेक एव नियामक इति वाक्यानन्तरं नान्यः पुरुषो अस्ति इति वाक्यस्य प्रागवर्णित सर्वनियामकत्व विशिष्ट पुरुषान्तरनिषेधपरत्ववत् प्रस्तुत सर्वनियन्त्रित्वादि विशिष्ट दृष्टान्तरनिषेधपरत्वं कल्पनीयम्। तो अस्य परमेश्वर व्यतिरेकेण अन्येषां केषाञ्चित् दर्शकत्वं श्रोतृत्वं मनन व्यापारादि संपादकत्वं नास्ति इति नान्योतोस्ति दृष्टा नान्योतोस्ति श्रोता इति वचनेन तत् निराक्रियते। और न हि परमेश्वर व्यतिरेकेण कस्य रूप लोकनादिमान् अन्यो नास्ति इति निषेद्धुं शक्यम्। तत् एकेन तत्र अन्यः अन्यस्य दृष्टत्व श्रोतृत्वं निषिद्धम् और परमेश्वर व्यतिरिक्तस्य रूपालोकनादि रूपालोकनादिकं निषिद्धं नास्ति इति निषेद्धुं शक्यम्। न हि परमेश्वर व्यतिरेकेण रूपालोकनादि लोकादिमान् अन्यो नास्ति इति निषेद्धुं शक्यम्। अर्थात् परमेश्वर व्यतिरेकेण रूपादिलोकनमान् अन्यः अस्ति इति निषेद्धुं शक्यम्। तत्र नया द्वित्रिस्थानेषु नास्ति इति निषेद्धुं शक्यम्। न च तस्य तस्मिन् ग्रामे अयमेव एकसर्वनियामकः इति वाक्यानन्तरं नान्यः पुरुषो अस्ति इति वाक्यस्य प्राग्वर्णितनियामकत्व विशिष्ट पुरुषान्तरनिषेधपरत्ववत् तत्कथं परमेश्वर व्यतिरिक्तस्य निषेधः कथं भवति। एकस्मिन्नेव ग्रामे कस्मिंश्चित् ग्रामे ग्रामणी इति ग्रामस्य ग्रामणी प्रधानं भवति, तस्यैव सर्व मुख्यत्वं भवति।
तो तद्व्यतिरिक्तः अन्यः नास्ति। ब्राह्मणी व्यतिरिक्तानामपि कस्यचित् मुख्यत्वं यदि कदाचित् सम्भवेत् चेत् तद्व्यावर्तनाय तस्मिन् ग्रामे अयम् एक एव सर्वनियामकः इति वाक्यानन्तरं नान्यः पुरुषो अस्ति इति वाक्यस्य प्राग्वर्णित सर्वनियामकत्व विशिष्ट पुरुषांतर निषेध परत्वं वर्तते। तद्वत् प्रस्तुत सर्वनियंत्रित्वादि विशिष्ट दृष्ट्यंतर निषेध परत्वं कल्पनीयम्। गौणं शिवमणि यप्पय्य दीक्षितस्य बहुदीर्घं भवति, अस्य वैदर्भी रीतिः वर्तते। अपि च रूपशब्दौ चक्षुश्रोत्रयोरिव मनोबुद्ध्योः नासाधारणविषयौ स्तः येन मननविज्ञानशब्दौ न तत्साक्षात्कारवाचिनौ स्याताम्। ततश्च अत्र मन्ता विज्ञाता इति अनयोर्मनननिधिध्यासनपरत्वं मनोबुद्धिकरणज्ञानपरत्वं वा वाच्यम्। तत् समभिव्याहरतः श्रोता दृष्टा इति पूर्वपक्षे प्राप्ते ब्रूमः। एतावता पूर्वपक्षः आसीत्। दृष्टा इति अनयोरपि वेदान्तश्रवण तन्मूल परमेश्वर साक्षात्कार परत्वं श्रावण चाक्षुष साक्षात्कार परत्वं वा वक्तुम् उचितम्। वेदांत श्रवण तन्मूल परमेश्वर साक्ष वेदांत श्रवण मूल परमेश्वर साक्षात्कार परत्वं भवति। श्रावण चाक्षुष साक्षात्कार परत्वं वा वक्तुम् उचितम्। अवश्यं च दर्शन श्रवणादौ चाक्षुष श्रावण साक्षात्कार वाचकौ इत्येव अभ्युपगन्तव्यं। न तु रूप शब्द साक्षात्कारत्व साक्षात्कारवाचकौ इति। न तथात्वे रूपं दिष्टं शब्दश्रुतम् इत्यादि प्रयोगाणाम् इंद्र इंद्राणीति इत्यादिवत् घटो दृष्ट इत्यादि प्रयोगाणां वरुण इंद्राणी पतिः इत्यादि प्रयोगवच्च आसमंजस्यं स्फुटी भवेत्। अच्छा, तो यत्र न तो रूप शब्द साक्षात्कार वाचकौ रूप शब्दः साक्षात्कार वाचकौ अस्मिन् प्रसंगे न सन्ति इति अस्य विचारः श्वः भविष्यति। यत्र किञ्चित् चिह्नितं क्रियते। जतिन शर्मा जी सन्ति क्यों? जतिन शर्मा जी हिमाचले स्थिताः देहल्यां वा? हिमाचले अस्मि स्वामी। भवतां ये पुरश्चरणं केन क्रियते? स्वामीजी अधुना तो मत्क्रीडितुं न दत्तम्। जी ऋषभ शर्मा जी का ऋषभरीतिकौ वर्तते। ऋषभ ऋतुकौ। जी सा। अच्छा, श्री गुरुभ्यो नमः। नारायण। इदानीं दिक्स्मृत्यौ शक्तौ लयक्रमं स्पष्टयन् शक्तेः स्वगोपन क्रीडा एव दृक्स्मृत्योः अस्तित्वनास्तित्वे इति दृढयति। दृक्शक्तिः स्मृतिशक्तौ लयक्रमं स्पष्टयन्। येषां लयः कथं भवति? पुरा प्रोक्तं यत् तत्र भगवत्या संविदात्मिकायाः असति स्मृतिवृत्तिः स्वयं स्वात्मानं स्मर्तुं स्मारयितुं वा न शक्नोति। दृक् स्मृत्योः शक्तौ लयक्रम शक्ति तत्व शक्त्यौ अर्थात संविदात्मिकायां लयक्रमं स्पष्टीकृत्वा शक्तेः स्वगोपन क्रीडा। शक्तेः स्वगोपन क्रीडा किं भवति? तिरोधान कृत्यं। पंचकृत्येषु चतुर्थः भवति तिरोधानो। स तस्मिन् तिरोदधे नैतद् दशकत् विज्ञातुं किमेतद् यक्षमिति। स तस्मिन् तिरोदधे। स्वगोपन क्रीडा एव दिक्स्मृत्योर अस्तित्व नास्तित्वे इति दृढ़यति।
सा प्रमातुरिह जीवितं स्मृति सा प्रमातुरिह जीवितं स्मृति यत्नतां प्रकटयत्यमुष्यया यत्नतां प्रकटयत्यमुष्यया या च दृग्जननि निहनुतेन ते या च दृग्जननी निहनुते न ते अप्युभे सह पुनर्विरूपताम्। अप्युभे सह पुनर्विरूपताम्। इच्छाशक्तिः हे जननी तत्र जननी यदानीम् इच्छायाः जगज्जननसंहाररूप क्रीडाशीले इच्छया यत्र इच्छाशक्ति सबलिता भवति तत्र जननी मातुः स्वातन्त्र्यशक्तिरूपम् एव ऊहनीयम्। जननी अर्थात हे स्वतंत्र शक्ति परमेशितु स्वातंत्र्य शक्ति रूपिणी जननी इच्छया स्व इच्छा रूपेण आविर्भूतया जगत जनन संहरण रूपण क्रीडाशीले इह जगति या स्मृति प्रमातुर्जीवितम्। प्रमातुः या स्मृतिर्भवति प्रमातुरिह जीवितं स्मृतिः तत्र स्मृति इत्यनेनैव सुप्तो किमासीत् तत्र प्रमेय अनुपलब्धौ तत्र प्रतिविज्ञा भवति सुप्तोऽहं न किञ्चिदवेदिशं सुखमहम् अस्वाप्सं न किञ्चिदवेदिशं यद्वा सुप्तोऽहं किल विललाप तत्र स्मृतिः यत्नतां प्रकटयति अमुष्य या स्मृतिः यत्नतां प्रकटयति या च दृग्जननी स्मृतिः और दृक्शक्तिः ते निह्नुतेन ते अपि ते निह्नुतेन उभे अपि सह दृक्शक्तिः स्मृतिशक्तिः प्रमातुः स्मृतिः प्रमातुर्जीवितम् और दृक्शक्तिः या च दृक् सा च ते अर्थात दृक्शक्तिः भवति दृक्शक्तिर्भवति दिव्याः रूपं स्पंदशक्ति दृक्शक्ति दृक्शक्ति या च दृक्शक्ति स्मृतिः भवति प्रमातुः जीवितम् अर्थात प्रमातृनिष्ठा भवति स्मृतिः और प्रमातुर्यत्नतां प्रकटयति और दृक्शक्तिः भवति तद्रूपं तवैव रूपं निह्नुतेन उभे अपि सह विरूपतां प्राप्नुत इति यदानीं दृक्शक्तिरूपिण्याः और स्मृतिशक्तिः अपि यदानीं अपि सह विरूपतां प्राप्नुत उभयोः वैरूप्यं तत्र वैरूप्यं भवति दृक्स्मृति और उदयास्ताभ्यां जगतः सृष्टिलयतां याति इति अत्र विरूपतां नाम तत्र सृष्टिप्रपञ्चः बीजरूपेण अवतिष्ठते निह्नुतेन उभेपि सह विरूपतां प्राप्नुत इति अस्य पदयोजना। हे जननी या यत्नतां प्रकटयति अमुष्य यत्नतां प्रकटयति सा प्रमातुः जीवितं स्मृतिर्भवति या च निह्नुतेन ते या च दृक् जननी ते अपि उभे सह या च दृक् जननी या च दृक् ये चकार दृक् शक्तिः तत्र सा ते या च दृक् सा ते निह्नुतेन ते निह्नुतेन अपि उभयोः संवरणेन उभयोः विलापनेन प्रपञ्चं लयं प्रपञ्चस्य लयः भवति विरूपतां प्राप्नोति तत्र अदर्शनं प्राप्नोति यद्वा विरूपतां प्राप्नोति उभे अपि सह विरूपतां प्राप्नुत इति योजना। विकल्पात्मके संसारे सा प्रसिद्धा पूर्वं महता कंठेन वर्णिता स्मृतिः प्रमातुर्व्यवहरणद्योतस्य यस्य कस्यापि जीवस्य जीवितम् आत्मा प्राणः या प्रोक्ता अमुष्य प्रमातुर्यत्नतां प्रयासं प्रकटयति आभासयति आभास एव वस्तुभूतः संसारः आविर्भूते तस्मिन् जीवानाम् आयासाः प्रारभ्यन्ते या च दृक्शक्तिः तस्यापि सैव कथा उभे अपि दृक्स्मृति एव निह्नुतेन अत्र निह्नवः ये निह्नुतेन इति पदस्य
प्रहाणम् अर्थः भवति, गोपनं वा अर्थः भवति? शर्मा महाभाग गोपनमेव आचार्य। निह्नुते हाँ। अपन्नवः तु अपनयनं भवति, यूङ् अपनयने अत्यंत प्रत्याग आचार्य मन्ये। इत्यादि का धातु कृते प्रत्यय हुनुंग धातु इसमें कृते प्रत्यय कृते सति गोपनम अर्थः भवति। अपनयनं वा निह्नुतेन निह्नुवेन गोपनेन उभेते सहैव विरूपतां गच्छता दृक्स्मृति विरूपतां गच्छता काली शक्तिर्विलासरूपे तस्या उदयास्ताभ्यां जगत् सृष्टिलयतां यातीति शक्तिस्थितिर्व्यज्यते अथैकम् इदानीम् इक्स्मृत्योः सृष्टिस्थितिरूपतां मुक्त्वा अवशिष्टानां संहार निग्रह अनुग्रहाणां व्यवस्थापिकात्वं निरूपयन् शक्तिस्तुतिम् आह। ये अस्य 12 पर्यन्तम् अत्र क्रम पंचक्रमाणाम् उत्पत्ति स्थिति लय तिरोधान इति क्रमचतुष्टयः यद्वा क्रमपञ्चकम् अत्र पुरस्कृत्य क्रमपञ्चकं पुरस्कृत्य भगवत्याः स्तवनं क्रियते महाकविना। दृग्विधत्त इह विश्वमम्बिके दृग्विधत्त इह विश्वमम्बिके तत् पुनः स्थिरयति स्मृतिस्तव तत्पुनः स्थिरयति स्मृतिस्तव तन्मिथो उपनिहिता निषीदसि तन्मिथोपनिहिता निषीदसि त्वं तु योगतमसीत्यनाश्रिता त्वं तु योगतमसीत्यनाश्रिता दृग्विधत्त इह विश्वमम्बिके दृक्शक्तिः मंत्रवीया शब्दराश्यन्तपूर्णा हन्ता नन्तस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्ति। तो दृग विधत्त यह विश्वम विके दृक् शक्तिरेव विश्वम विधत्ता ये स्फुरत्ता वाद पक्षे संवित स्फुरणम एव दृक् शक्ति तया संपूर्णम शब्दराश्यंत पूर्णा दृक् शक्तिरेव विश्वादि आकारेण स्फुरति तत्स्थिरयति स्मृतिस्तम। बौद्धानां तव स्मृति अवच्छिन्ना स्मृतेः अवच्छेदकत्वं नास्ति इति केषाञ्चित् मतं तत् पुनः स्थिरयति स्मृतिस्तव तत् विश्वं तव स्मृतिः स्थिरयति दृक्शक्तिः विश्वं विधत्त और स्मृति शक्तिः तस्य स्थैर्यं भवति तर्ह्येव तद्घटस्तद्घटः पुरा यत् अवलोकितं तस्यैव संस्कारेण तस्यैव प्रत्ययानां प्रतीतीनां स्थैर्यं भवति बुद्धौ। तन्मिथोपनिहिता निषीदसि तो भवती दृक्शक्तिम् उपनिहिता और स्मृति शक्ति उपनिहिता निषीदसि अर्थात सर्वाधारत्वेन विराजमाना त्वं तु योगतमसि इति अनाश्रिताः। योग यतत्र तन्मिथोपनिहिता निषीदसि योग शक्ति और स्मृति शक्ति की उभयोः यत् सामरस्यं तस्मिन् निहिता निषीदसि तिष्ठसि त्वं तु योगतमसि इति अनाश्रिता तत्र योगे निषीदसि तमसि इति अनिश्चिति अनाश्रिता भगवती अनाश्रिता अनाख्या अनाश्रिततत्वे योगेऽपि तमसेवा भवति किं निषीदसि तत्र भवती संविदात्मिका सपि भवत्याः स्फारः यथावत् वर्तते नोदेति नास्तमायाति संविदेशा स्वयं प्रभा। योगे तमसि योगः नाम प्रवृत्ति विश्वं विश्वधारणादि प्रवृत्ति प्रकाशं च प्रवृत्तिं च मोहमेव च पांडव न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति उदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो तिष्ठति नेङ्गते।
इह जगति दृक्शक्तिर्विश्वं विधत्ते निर्मिमीते तव स्मृतिः सृष्टं जगत्पालनेन स्थिरं करो। तन्मिथोपनिहिता मिथ शब्दो अत्र आकारान्तः प्रयुक्तः छन्दो भङ्गभयात्। तन्मिथोपनिहिता तन्मिथोपनिहिता उपनिहिता, ये तन्मिथोपनिहिता अकारान्तः प्रयुक्तः, आकारान्तः न अभिमाशं मसं कृत्वा छन्दो अंगम न कारयेत्। शांत मिथस् शब्दो अन्योन्य रहस्यार्थकः तयोर्मिथो अन्योन्य मध्ये स्वात्मानं निधाय संहार निग्रहानुग्रहाणां कृत्यानां व्यवस्थायै त्वं योगश्च तमश्च इति इतरेतरद्वन्द्व योगद्वन्द्वः। योगेन इच्छानुग्रहयोः तमसा च संहारस्य नियमनाय तिष्ठसे। अर्थान्तरऊहे तमः भवति किं बीजावस्थापन प्रविलापनतस्तामे बीजावस्थापनं यावत् तमः प्रविलापनं भवति योगः। तमसि पुनः प्ररोहः भवति संसारवृक्ष संसारबीजस्य प्रविलापने सति तस्य पुनः प्ररोहः न भवति। अतएव प्ररोह प्रसंगेपि और प्रविलापन प्रसंगेपि भवति यथावत् तत्र तिष्ठसि नियमनाय तिष्ठसि। जीवात्म परमात्मनोः ऐक्यमेव योग इति आख्यया स्वात्मा भेदेन अवस्थापनम् एव अनुग्रहः। निग्रहोऽप्यनुग्रहाय एव इति वचनात् निग्रहोऽपि उक्तार्थत्वेन गृहीष्यत इति योगतमसा। निग्रहोऽप्यनुग्रहाय एव। महेश्वराविनव गुप्ताचार्यस्तु कथयति सृष्ट्यादीनां समेषां चतुर्णां कृत्यानाम् अनुग्रहैक प्राधान्यत्वात् प्रवृत्तिर्भवति। परात्रिशिका विवरणे महेश्वराविनवगुप्तः सृष्टिकृत्यस्य अनुग्रहाय एव प्रयोजनं स्थितिरपि अनुग्रहाय एव प्रयोजनं संहारस्यापि अनुग्रहाय एव प्रयोजनं निग्रहस्यापि अनुग्रहाय एव प्रयोजनं। तत्र उपरि प्रोक्तं कतिविधा निग्रहाः भवन्ति। केनचित् स्वनिष्ठनिग्रहः अन्यस्य कस्यचित् निग्रहेण तस्यैव अनुग्रहः भवति। अन्यस्य निग्रहेण अन्यस्य निग्रहः भवति अनुग्रहः भवति। कस्यचित् निग्रहेण अन्यस्य निग्रहेण उभयोः निग्रहं भवति। निग्रहीतुः अपि अनुग्रहः भवति अनुग्रहीतुः अनुगृहीतस्य अनुग्रहः भवत्येव। एवं ये क्वाधीतम् अस्माभिः शिवार्गमणिदीपिकायाम्। इति वचनात् निग्रहोऽपि उक्तार्थत्वेन गृहीष्यत इति योगतमसि आस्थाय कृत्यद्वयं तमसो बाहुल्येन संहारं च कुर्वति निषीदसि सुखेन स्वाभिन्नं कृत्य पंचकं निर्वहसि। स्वरूपतस्तु त्वं युगपदेव निश्चयेन अनाश्रितरूपतया विराजसि। न आश्रितं कृत्य पंचात्मकं कृत्य जगत्कृत्यं यस्यां सा तथोक्ता अनाश्रिता। यद्वा शिवस्यापि अनाश्रितैनां प्रतते तो शिवस्य शक्तिपक्षे उभयोः अविनाभावपक्षे अनाश्रितभुवनम् आश्रित्य भगवती वर्तते। मालिनी विजय तंत्रे शिवस्य उपरि भवति अनाश्रितः ततोपि परि भवति अंडजः ततोपि परि भवति शाम्भवः ततोपि परि भवति शाक्तं ततः अपि उपरि भवति शाम्भवम्। तो एवं अनाश्रितोपरि अपि भुवनानि सन्ति। तो तत्र जगत्कृत्यम् अनाश्रितं कृत्य पंचात्मकं जगत्कृत्यं यस्यां सा तथोक्ता शिवस्य अपि अनाश्रितैनां प्रतते और अविनाभाव व्यपेक्षया सा शक्तिरपि अनाश्रिता एव। प्रलीन क्षोभात्मिका निस्तरंग महोदधिकल्पा स्वात्मोन्मुखी विश्रांत्यवस्था अनाश्रिता इत्युच्यते। देखो यत्र शिशुक्षोन्मेष वर्ज्या स्वमहिम्नि यत् अवस्था यत् स्वमहिम्नि अवस्थितिर्भवति यद्वा चैत्य स्पर्श प्रमेय संकोच वर्जिता या सदा तथा सुसंविदाकारतया अवस्थितिः सा भवति अनाश्रिता। युगपदेव विश्वमय विश्वोत्तीर्णा अवस्थापना
अवस्थापन्नायाः किं दुष्करम्। अनाश्रितव्यवस्थायाः प्रविभागशः परिज्ञानाय न कोऽप्युपायः प्रभुः। प्रक्रियात्मके हि पथि मतभेदेन व्याख्यान संभावना गर्जति। आख्या अनाख्य अनाश्रित अनुत्तरादि शब्दबोध्यायाः तस्याः किं स्वरूपं कस्योपायः परिज्ञानस्य इत्यादि जिज्ञासायां मौनमेव वरम्। एकम् अनाख्य अनुत्तर इति पदस्य षोडशविधो अर्थः क्रियते। परात्रिशिकायां महेश्वरामिलगुप्तेन षोडश प्रकारार्थः कृतम्। एवम् अनाख्य इत्यस्य अनाश्रित इत्यस्य केवलम् अर्थावबोधाय एव अशेष आगमशास्त्रं पर्यालोचनीयम्। आलोड्य अनाश्रितस्य अनाख्यः भवति प्रायशः अनाख्यः सृष्टि स्थिति संहार और अनाख्य और भाषा इति क्रमपञ्चके अनाख्यः भवति चतुर्थः क्रमः। पंचमः क्रमः अनुग्रह प्रधानं भवति अनाख्य और भाषा निग्रह प्रधान तिरोधान प्रधानं भवति अनाख्य क्रमः और अनुग्रह प्रधानं भवति भाषा क्रमः। अनाश्रित अनुत्तरादि शब्दबोध्यायाः तस्या किं स्वरूपं कस्य उपायः परिज्ञानस्य इत्यादि जिज्ञासायां मौनमेव वरम् इत्यत्र तत्र केवलं गुरोः परम्परातः एव परम्परातः एव प्राप्तव्ये अर्थे ग्रन्थादिषु लेखनेन पुस्तकादि निरीक्षणेन तदधिगन्तुं न शक्यते। कुत्रापि अलेख्यत्वात् इत्यपि लिख्यते माहेश्वराविनोक्तेन। किन्तु मौनमेव वरम् अत एव उक्तं केनचित् परमज्ञधुरन्धर भक्ताग्रगण्येन अपरोक्षे भवत्तत्त्वे सर्वतः प्रकटे स्थिते यैरुपाया प्रतन्यन्ते नूनं त्वां न विदन्ति ते। य उपायजानं न शिवं प्रकाशय यैः उपायाः प्रतन्यन्ते। अपरोक्षस्य साक्षात्कार्ये उपायानां किं प्रयोजनं। भवत्तत्त्वे सर्वतः प्रकटे स्थिते अत्यन्तस्फुटवत् प्रतीते तु तस्य ये उपायाः प्रतन्यन्ते नूनं निश्चयप्रजं यत् उपायैः भवन्तं कोऽपि प्राप्तुं न शक्नोति। उपायजालं न शिवं प्रकाशय। इदानीं जगन्मय्याः तदुत्तीर्णस्वरूपायाश्च दिव्याः भेदं पत्यान्तरेण प्रबोधयन् शिष्यबुद्धिवैषद्यफलकं पत्यं स्तौति। अत्र अन्यतपि वर्तते उत्पलदेवाचार्यस्य न ध्यायतो न जपतो स्याद्यस्या विधिपूर्वकम् एवमेव शिवाभासः तं नुमः भक्तिशालिनम्। एवमेव नाम उपायमन्तरे उपायमन्तरेणैव यस्य स्वसंविदाकारतया शिवाभासः भवति यस्मै तं भक्तिशालिनं नुमः। जगन्मय्याः तदत्पूर्णस्वरूपायाश्च शाक्तपक्षे षट्त्रिंशत्तत्त्वात्मकं जगत् भगवत्याः तत्र जगन्मयत्वम् और जगदुत्तीर्ण विश्वोत्तीर्णत्वं विश्वमयत्वं च उभयत्र वर्तते। अत्र केषाञ्चित् मते केवलं विश्वोत्तीर्णत्वं भवति तद् शैवपक्षे शिवाद्वैतपक्षे और त्रिकपक्षे भवति जगन्मयत विश्वात्मकत्वं विश्वोत्तीर्णत्वं और केवलं शाक्तपक्षे अर्थात त्रिक स्पंद शास्त्रिणां मते केवलं जगन्मयम् एव भवति जगदुत्तीर्णं न भवति। देव्या भेदं पत्यान्तरेण प्रबोधयन् शिष्यबुद्धिवैषत्यफलकं पत्यं स्तौति। अनेन व्याख्यात्रिणा अस्य अग्रिमस्य शिष्यबुद्धिवैषत्यम् इति दृष्टफलं प्रोक्तम्। अस्य परिशीलनेन देव्याः आगमरहस्यावगतिः भवति भगवत्याः प्रसादनम् अपि भवति। किन्तु अस्य दृष्टं फलं शिष्यबुद्धिवैषत्यम्। शिष्यस्य बुद्धिः विशदायते। सृष्टिपालन सृष्टिपालन निरोधरक्षणा रूपतां बहसि बिन्दुलक्षणा
रूपतां वहसि बिन्दुलक्षण तद्विलक्षणपदा त्वमम्बिके तद्विलक्षणपदा त्वमम्बिके चिन्मयी पुनररूपमुच्यसे। चिन्मयी पुनररूपमुच्यसे। रूपतां वहसि बिन्दुलक्षण। सृष्टिः पालनं तिरोधान निरोध संहारः तद्भवति बिन्दौ। बिन्दुः भवति तृतीयः अर्थात एवं बिन्दुलक्षणा भवत्याः स्वरूपं स्वरूपं भवति लक्षणं। स्वरूपं रूपतां वहसि बिन्दोः रूपत्वम् अर्थप्राधान्येन रूपाश्रितं भवति सृष्टिः पालन निरोधः निरोधात्र संहारमपेक्षया। बिन्दुः चतुर्था बिन्दुलक्षणा रूपतां वहसि तद्विलक्षणपदा अर्थात रूप विलक्षणः सृष्टि स्थिति तिरोधान और तृतीय सृष्टि स्थिति लय और तृतीय तिरोधानादिभ्यः विलक्षणपदा त्वमम्बिके चिन्मयी अरूपमुच्यते। अर्थात रूप अत्र रूप इति पदेन केवलं ये नीलपीतादि सुख वैचित्र सुख प्राण नील रूपादि मूर्तं रूपम् अत्र नाभिप्रेतं। रूपं नाम बिन्दोः बैन्दवं भवति रूपम्। अर्थ प्राधान्यात् बैन्दवं नाद प्राधान्येन नादः शब्द प्राधान्येन भवति नादः और अर्थ प्राधान्येन भवति बिन्दु। तो यावत् सृष्टि स्थिति लय तिरोधान इति त्रयाणां प्रसंगः तावत् भगवती बिन्दु रूपं धारयति और एभ्यः अतीता नादात्मना चिन्मयी अरूपा अर्थात रूपादि विनिर्मुक्ता तद विलक्षणा भवति अरूप इति पदेन निर्दिश्यते। स्पष्टम्? जी स्वामीचरण। तस्य व्याख्यात्रिणा हे परावाग्रूपिणी भगवती सृष्टिपालन निरोधा च लक्ष्यन्ते यया सा तथोक्ता बिन्दुलक्षणा तो। पारमार्थिक मूल प्रकृति अविभक्तांतर्मुखी या सत्ता सृष्टुन्मुखत्वं ततो निश्रम्य तरंग मूलभूत प्रेरक मरुत व्याप्त समुद्र क्षोभजन्य स्थूलत्वलाभात घनीभूततया बिंदुतां लभ्यते। सच बिंदु अनादिशुभाशुभ कर्म प्रवण प्राणी चक्राद भिन्न इति मन्यते। तस्मादेव कालक्रमेण पुनस्त्रैविध्ये अपर बिंदुनाद बीजक्रमेण सृष्टि विधिर्विकसितः बिंदोः सकाशाद रवः। बिंदोः रवः और रवात तमेवं ये रवा इति ये तत्व की मासी जी बौद्धि भट्ट जी सात्रे रवात रश्मया इति। हाँ तमेदं नादं रवः इति श्रुतिविदो विदुः ये वर्तते तस्मिन् प्रपंच सारे। जी स्वामीचरण। रवः इति रवः तेन निरपेक्ष रवः श्रुति महदादि पृथिव्यंत तत्त्वनिवः शक्ति संगमतंत्रानुसारं कुंडलिनी शक्तिरेव काली सा स्वयं प्रेक्षमाणा मायात्वेन रूपांतरिता मानसिकं शिवं भरतु रूपं सृष्ट्वा तेन समं चिरम् अरमथ। केवलं शक्ति संगम तंत्रे नास्ति ब्रह्मांड पुराणे भी वर्तते अस्माकं श्रीविद्याक्रमे भी वर्तते निज भर्तृमुखाम्बोज न ये ब्रह्मांड पुराणे भगवत्या ललितांबिका स्वसंकल्पे नैव कामेश्वरं निर्मितवती। तो भर्तृरूपं शिवं सृष्ट्वा तेन समं चिरम् अरमत। तयोराश्लेषाद् उत्पन्नेन बिन्दुना कापि मानसी शक्तिः परात्पररूपा महाकाली संज्ञा लोके प्रसिद्धा भवत् एतत् सर्वम् अभिप्रेत्य उक्तं बिन्दुरूपा रूपतामाकारवत्तां वहसि धारयसि तदुक्तं तया एव प्रपञ्च प्रवाहः प्रासरद् इति वक्तुरभिप्रायः। अंतर्मुखतया तस्माद् विलक्षणं भिन्नं पदं स्वरूपं यस्याः त्वं चित्प्राचुर्यात् चिद्रूपा जाता। तस्मात् बिन्दुरूपात् अंतर्मुखतया यस्माद् विलक्षणं भिन्नं पदम् अस्यां परिणतौ पुनरूपतां यथा स्यात् पुनः अरूपतां यथा स्यात्। अतः अरूप इति पदं नत्र बिन्दोत्तीर्ण
दशाम् अपेक्षप्रोक्तम्। तत्र भगवत्या तत्र अरूपं नाम यथा रूपादि करपादादि अवयवाः अवयवरूपम् अवयवाकारः रूपम् अत्र नाभिप्रयुक्तम्। वैन्दवरूपं ये समष्टि ये किं भवति अर्थजातम् अर्थात्मकः बिन्दुः अत्र नादबिन्दु बीजरूपेण या भगवत्या स्थितिः सा स्वरूपम् और ततोपि उत्तीर्ण अतीता भवति अरूपम्। तथा लोके विधीयसे एतेन स्वरूपारूपभेदेन द्विधा भूता त्वं क्रमतया अक्रमतया च। ये लौकिकानां स्वरूपारूपभेदेन भगवान् निर्गुणः अपि भवति सगुणः अपि भवति एतावता एव लौकिकेभ्यः साधारणेभ्यः ज्ञातम्। किन्तु आगमरहस्य वेत्तारः नाद इत्यस्य परतरे भवति अरूपम्। ततः पूर्वं सृष्टिस्थितिलय और बिन्दु परिमितं भवति स्वरूपम्। तद्विधा भूता त्वं क्रमतया अक्रमतया च एकदा एव भासते। उभयोः अविनाभावात् स्वरूपारूपयोः कश्चित् भेदः नास्ति। तेन साधारणबुद्ध्या असंलक्ष्यगतिका दुरूहतया असंवेद्या पुण्यविकलैः ये पुण्यविकला प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। अकृतपुण्यः भगवत्या स्तवने अर्जने इत्यादौ तस्य प्रवृत्तिरेव न भवति। पुण्यविकलानां दुरूहतया असंवेद्या। तत्रोक्तं पीठेश्वर्या महाघोरा मोहयन्ति मुहुर्मुहुः। भगवत्या या चित्शक्तिरश्मयः ताः भगवत्याः यथार्थं स्वरूपं ज्ञापयितुं तैः न दीयते केनापि अधिगन्तुम्। अन्यत्रापि पुरारातेरन्तः पुरमसि ततस्तच्चरणयोः सपर्या मर्यादा तरलकरणानाम् असुलभाः। ये निरुद्धचित्तवृत्ताकाः सन्ति कृतपुण्याः किम् अवहितकरणेन्द्रियसञ्चारवताम् एव तस्मिन् भगवत्याः बैन्दवे स्वरूपे और नादात्मके अरूपे गतिर्भवति। महामहनीया इति काल्याः स्तुतिः। अतः परं सृष्टिप्रलययोः प्रमातुर्भोक्तुर्जीवस्य का स्थितिः आसीत् अस्ति चेति भेदं प्रस्तुन्वन् मातरं स्तौति। भोग्यभोक्तृमयगा विमर्शगा भोग्य भोक्तृमयगा विमर्शगा देवी मां चिदुदरे दृढां दशाम् देवी मां चिद उदरे दृणां दशाम् आर्पयदनलसोममिश्रणः आर्पयदनल सोम मिश्रण तद्विमर्श इह भानुजृम्भणः। त्वद्विमर्श इह भानुजृम्भणः। चिदुदरे दृढां दशाम् आर्पयत् अनल सोम मिश्रण तद्विमर्श इह भानुविजृम्भणः। तद्विमर्शाकारः स्व अग्निः अनलात्मकः। ये भानुजृम्भणः सूर्यकुण्डलिनी सोमकुण्डलिनी इति त्रिप्रकाराः भवत्याः विमर्शः तस्य जृम्भणं भवति। कथं यदानीं भवति विमर्शे भोक्तृभोग्यमयगा विमर्शगा हे देवी मां चिदुदरे दृढां दशाम् आर्पयत्। चिदुदरे चैतन्यगर्भे यदानीं मां स्थापयति भवती यदानीं स्थापयिष्यति तदानीम् एतेषाम् अग्निकुण्डलिनी सोमकुण्डलिनी अग्निकुण्डलिनी सूर्यकुण्डलिनी सोमकुण्डलिन्याः कुण्डलिनी रूपेण भवत्याः जृम्भणम् अर्थात् आविर्भावः स्यात्। इच्चिदुदरे भोग्य भोक्तृमयगा विमर्शगा विमर्शस्य विमर्शरूपिण्याः भोक्तुरेव भोग्यरूपेण सदा सर्वत्र अवस्थिता इति वचनात् भोक्ता एव भोग्यरूपेण अवस्थिता त्रिपुटीरूपेण एका एव संविदात्मिका भगवती स्थिता भवति। तस्मिन् चिद्रूपे उदरे गर्भे दृढां दशां मां दृढां दशाम् आर्पयत् दृढां दशाम् अर्पयत् इति वा अर्पयन्
अस्य विवरणं स्वः विचारयिष्यामः। आर्पयत् इति अर्पयति वा आर्पयत् इति वा? आर्पयत् दत्तवती, आर्पयत् अर्पणमेव तावत्, दत्तवती आसीः। अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे। सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंजीकृत्य विदायिने चिदानंद कन श्री गुरु स्वामी नमः।